नैवेद्यं समर्पयामि। मुखवासार्थे पूगे फला ताम्बूलं समर्पयामि। दास्यवान् दक्षिणां समर्पयामि। ॐ चत्वारि शृङ्ग त्रयो अस्य पादादेशीरिके सप्तस्तासो अस्य त्रिधावद्धोरिकवोरो रवीति महो देवो। समर्पयामि। नमस्कारां समर सूर्यमण्डलाय नमः। ॐ ओहविकमूर्धको समग्रभमुपय मगेतो सिन्धाय त्वाजुषं गृह्णामि गदेजो निरिन्द्राय त्वाजुषदमम्। सूर्याद्यावाहित अधिदेवता प्रतर पंचखाद्य नैवेद्यम। ॐ प्राणाय स्वाहा। पानाय स्वाहा। ॐ ज्ञानाय स्वाहा। उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। अच्युपालन नैवेद्यं समर्पयामि। मुखवासं पूगी फलं ताम्बूलं विवाहक्षणां समर्पयामि। मन्त्रपुष्पाञ्जलिः। ॐ आग्रणे रजसा वर्धमानो निवेशयन्नमृतं वर्धञ्च हिरण्ये भानोजुदेवोमिस्तो बुधस्य गुरुस्य शुक्राशरणाकेत्वा सर्वे ग्रहासानुकूला भवन्तु। प्रार्थनापूर्वक नमस्कारं करोमि। ॐ त्र्यम्बकं यजामहे सुकालोद्भव पुष्पं समर्पयामि। धूपं दीपं समर्पयामि। देवाय भवाय च नमः। शङ्कराय च महेश्वराय च नमः। सनिं।